सुवंजावान विदते कूजकमाया स्तुष्टुवागुसस्तानु निर्व्याजे माहिते युर्गंतो आदित्यर्जौरातिवीरन् तारिक्षावादित्यर् माता स पिता स पुत्राः विश्वे देवा अदितिः पञ्च जना अदित्यर्च तमदित्यर्जारितवम् यौः शान्तिरन्तरिक्षम् पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः अनसभातायाः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वतो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः समे हसे ततो नो अभयंकुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः